सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्। सर्वचैतन्यरूपां ताम् आद्यं विद्यं च धीमहि बुद्धिं या नः प्रचोदयात्।